सर्वेभ्यो नमः। संस्कृत श्री अनुदिनं समेधते। मया प्रतिमासं तिस्राः पञ्चशः वा ग्रन्थाः संस्कृत भाषोपनिबद्धाः संस्कृत साहित्य विषयकाः अन्यासु भाषासु विरचिताः वा प्राप्यन्ते। महत्कार्यं संस्कृतानुरागिभिः सुरसरस्वती सेवकैः विधीयते इति न संशीतिः। मया यथाशक्यं यानि यानि नवीनानि पुस्तकानि मया प्राप्यन्ते तेषां चर्चा नवीनप्रकाशनानि इति श्रृङ्खलायां विधीयते। 24तमोऽयम् उपक्रमः अस्याः श्रृङ्खलायाः अद्य वर्तते। अद्य तावत् 5 संस्कृत भाषा विषयकाणां संस्कृते निबद्धानां वा ग्रन्थानां विमर्शः मया विधास्यते। तत्र महानयं प्रमोदस्य अवसरः वर्तते यद् कश्चन अत्यन्तमेव स्वागतार्हः उपक्रमः विहितः धीमता श्रीमता विद्वत्तल्लजेन व्याकरणमहापण्डितेन आचार्य आजादमिश्रेण तत् सम्पादितं श्रीमद्भागवत महापुराणस्य खण्डत्रयं प्रकाशितं वर्तते। एतत् नवीनं संस्करणं श्रीमद्भागवत महापुराणस्य यद् वर्तते तत्र श्रीधर स्वामी विरचित भावार्थ दीपिका सा विलसति। तदनन्तरं हिंदी रूपांतर पदच्छेद पदार्थ टिप्पणी ग्रंथकृता विहिता आदित्य नाम्नी टीका इति नवीनं संस्करणं इत्येतैः समुद्भासितं आजादमिश्रवर्येण प्रस्तूयते। श्रीमान् आजादमिश्रः श्रीमद्भागवते कृतभूरि परिश्रमः। यद्यपि नाना संस्करणानि श्रीमद्भागवत महापुराणस्य उपलब्धचराणि वर्तन्ते, नाना टीकाः अपि प्राप्यन्ते। 32 टीकोपेतं संस्करणं गुजरातस्थ भागवत विद्यापीठतः प्रकाशितं। विदुषां कृते अत्यन्तमेव उपादेयं तद् वर्तते। किन्तु एतादृशं संस्करणं एतादृशं प्रकाशनं सर्वजनोपयोगी न भवति। जनसामान्यस्य कृते श्रीमद्भागवतं कथम् उपलभ्येत? निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रव संयुतं श्रीमद्भागवतं यद्वर्तते तस्य आलयं रसं पातुमिच्छताम् अपण्डितानां कृतेऽपि सम्पिण्डितं पंडितप्रवरेण आजादमिश्रेण सर्वथायम् अत्र विधाय प्रस्तुतं। सर्वथा अभिनन्दनार्हः अयम् उपक्रमः। अत्र निर्णयसागरीयः पाठः ऊरीकृतः। अन्येषु संस्करणेषु ये पाठाः उपलभ्यन्ते ते अपि परामृष्टाः। विशेषतः गीताप्रेस गोरखपुर संस्करणं परामृष्टम्। भावार्थ दीपिकायाः श्रीधर स्वामी विरचितायाः टीकायाः अनन्तरं पदच्छेदः, ततश्च अन्वयार्थः, ततश्च हिंदी भाषायां सरलः श्लोकार्थः, आदित्य टीकायां सोपज्ञा विशद व्याख्या ग्रंथकृता आजादमिश्रेण प्रस्तुता इति चतुरस्र रमणीयं संस्करणमेतद् वरीवर्ति। 3 खण्डाः अद्यावधि प्रकाशिताः, 3 स्कन्धाः तेषु पूरिताः। अवशिष्टाः खण्डाः अपि शीघ्रं प्रकाश्यतां यास्यन्ति। दीर्घायुः शतायुः महापण्डितः आजादमिश्रो भवेत् इति सर्वे वयं कामयामहे। अस्याः मम यूट्यूब धारावाहिन्याः सर्वेपि प्रेक्षकाः मन्ये शुभकामनाः वितरन्ति अस्य दीर्घायुषः कृते, अस्य स्वास्थ्यस्य कृते। द्वितीयं पुस्तकं वर्तते प्रतिभादूतम्। अत्यन्तमेव रमणीयं काव्यं। प्रणेता अस्य वर्तते शतावधानी रा गणेशः। शतावधानी न केवलं महापण्डितः, महाकविरपि अयं वर्तते। संस्कृत विद्या परंपरायां, काव्य परंपरायां
शतावधानी गणेशः साक्षात् विघ्न विनायको गणेशो राराजते। शतकृत्वं प्रसरति शतावधानिनः तीक्ष्णा प्रज्ञा। अतएव शतावधानीति उपाधि रेतस्मिन् सर्वथा श्लिष्यते। अस्य असाधारणी वैदुषी तथैव यथा अस्य वैदुषी वर्तते तथैव वैचित्र्य विच्छित्य विशेष रम्या कवितापि अस्य मनोहारिणी वर्तते। यस्याः प्रत्यग्रं निदर्शनं वर्तते प्रतिभादूतं नाम काव्यं। बेंगलूरस्थात् प्रहर्ष प्रकाशनात् प्रकाशितं काव्यमेतत्। अत्र स्वकीयां प्रतिभामेव दूतीं विधाय अपार संस्कृत साहित्य पारावारस्य नौ यात्रां कारयन् कविः कालिदासं तं प्रापयति इति काचन सर्वथा अक्षुण्णा नवीनैव उद्भावना शतावधानिना अत्र विहिता। कालिदास भावनया भावितो अयं कविः वर्तते। अनुकरणमपि यदि क्रियेत तर्हि कालिदासस्यैव कथं न क्रियेत इति तस्य आशयो वर्तते। काव्यस्यास्य उपोद्घाते तेन स्वयमेव अयम् आशयः स्फोरितः। विशिष्य सायणाचार्यस्य प्रशस्तिमिमाम् उद्धृतवता पदवीं कालिदासस्य ललितां मृदुभिः पदैः अशक्नुवन्त्यहो गन्तुं पश्यन्तोऽपि कवीश्वराः। केभ्यः स्रोतोभ्यः अयं सूक्तिः चिनोति। अयं पंडितः सायणाचार्यस्य इयं सूक्तिः मया नैव ज्ञायते स्म। यद्यपि कालिदास विषयकाणां सूक्तीनां मया सञ्चयः कृतः, किन्तु सायणाचार्येण सुभाषित महानिधि तस्य प्राप्यते अहं तत्र न दृष्टवान्। इयं सूक्तिः कालिदास विषये सायणाचार्यस्य वर्तते। सायणाचार्यस्य अयम् अभिप्रायः प्रतीयते यत् कवीश्वराः कालिदासस्य पदवीं गन्तुम् अभिलषन्ति, तस्य पद्धतिम् अनुहर्तुम् इच्छन्ति, किन्तु न शक्नुवन्ति इति तादृशी पद्धतिर्वर्तते महाकवेः कालिदासस्य। मम तावद् अनुभवः किञ्चित् भिन्न एव वर्तते। एवं प्रतीयते यत् कालिदास भावनया भाविताः ये नवीनाः रचनाकाराः संस्कृते कवयन्ति ते बलादेव तस्य पद्धतिं वा अनुसर्तुं विवशाः भवन्ति। कालिदासं परिहरामि, त्यजामि, स्वकीयमेव मार्गं चिनुयाम् इति संकल्पं कृत्वापि यदि अहं रचनायां प्रवर्ते तर्हि बलात् कालिदास भारती मानसम् आक्रामति। कालिदास प्रभावम् अन्यथा कर्तुम् अहं कथं शक्नुयामिति स्वेच्छया तत्पदवीं परिहरन्तोपि सरस्वत्या तामेव पदवीम् अनुधावन्ति नवीनाः प्रतिभावन्तोपि कवयः। वयं न रचयामः, न वा वयं कवयामः। कालिदासो बलात् अस्माकं चेतनाम् आयत्तीकृत्य किमपि लेखयति, किमपि घटयति, किमपि वा रचयतीति मया धरित्री दर्शन लहरी काव्ये एतादृशाः क्वचित् अभिप्रायाः प्रकटीकृताः। तां च कालिदास पदवीं कालिदास पद्धतिम् अतिक्रान्तुम् अहं कथं शक्नुयाम् इति काचन अनुसन्धित्सापि स्वकीया तत्र मया सूचिता। विस्तरभयात् तत्प्रसङ्गं परित्यजामि। प्रतिभादूत काव्ये कालिदास छाया उन्मिषति। अन्यच्छाया योनि काव्यस्य मनोहारिता सौन्दर्यम् अत्र उद्भिद्यते, किन्तु कालिदासातिक्रमोऽपि अत्र तथैव विलसति, तथैव सौन्दर्यं सृजति इति कश्चन विशेषः। कालिदासस्य मंदाक्रांता कथं मन्दं मन्दं चेतः आक्रामति। ये दूतकाव्यं प्रणयन्ति ते मंदाक्रांतां नैव त्यजन्ति, छन्दस्तु तदेव ते गृह्णन्ति। अनेन कविना तु अन्यदेव छन्दः गृहीतम्। सर्वथा अल्पप्रयुक्तं छन्दः मत्तेव विक्रीडितं नाम तेन उपात्तम्। शार्दूल विक्रीडिते एव एकं लघुवर्णम् आदौ यदि योज्यते मन्ये तर्हि मत्तेव विक्रीडितं छन्दः संजायते इति पठता मया अनुभूतं। विस्तरशो अहं लक्षणादिकं नैव दृष्टवान्। अनुसन्धेयं
लक्षणमस्य वर्तते। प्रायशः समयः न भवति त्वरया तत्र एतादृशाः वार्ताः देयाः भवन्ति, किन्तु छन्दश्शास्त्रं नाम महान् पारावारः वर्तते। तत्र सहस्रं छन्दांसि चर्चितानि सन्ति, तेषु अनेन कविना मत्तेव विक्रीडितं चितम्। रमणीयः प्रयोगः अस्य छन्दसः अनेन कविना विहितः। अहं मन्ये यद् एतस्य छन्दस्य ग्रहणं दूतकाव्यपरम्परायां नान्येन केनापि कविना एतावता व्यधायि। इयमपि अत्र नवीनता वर्तते। पृथ्व्यादूतस्य पन्थाः सर्वथा भिन्नः, मेघदूतस्य मार्गः भिन्नः वर्तते। इयं या भिन्नता वर्तते सा किमपि कामनीयकम् अत्र पुष्णाति, कामपि विच्छित्तिं विरचयति। कवि अत्र अस्मिन् प्रतिभादूतकाव्ये समाधिस्थः स्वकीयां प्रतिभामेव जागरयति, स्वकीयां प्रतिभामेव आह्वयति, स्वकीयां प्रतिभामेव संबोधयति। प्रतिभा जागरणम् अत्र अस्मिन् काव्ये कविना कवेः अभिप्रेतं वर्तते। प्रतिपद्यं श्लिष्टैः वचोभिः प्राचीनानाम् अर्वाचीनां प्रथितयशसां केषाञ्चित् कविमूर्धन्यानां विपश्चितपश्चिमानां वर्णनं कविना कृतम्। मदीया प्रतिभा एतान् कवीन् एतान् पंडितान् परामृशतु इति तस्य कामना वर्तते। अनया यात्रया प्रतिभाया या इयं यात्रा वर्तते। अस्माकं सर्वेषां प्रतिभा एवमेव यात्रां करोति, किन्तु प्रतिभायाः दौत्यं परिकल्प्य तस्याः प्रतिभायाः यात्रायाः मार्गम् अनेनैव कविना तस्याः प्रतिभायाः मार्गः अनेनैव कविना अन्विष्टः एवं च निरूपितः इति अत्र काचन मौलिकता नवीना दृष्टिः विलसति। ये पंडिताः ये कवयः अत्र चर्चिताः सन्ति, तत्र कीदृशी विदग्धता गणेशकवेर्वर्तते, तेषां समग्रम् अवदानम् एकैकं पद्ये एकैकस्मिन् पद्ये साकारतां नीतम्। विशिष्य अस्मादृशां कृते महानयं प्रमोदस्य विषयः वर्तते यद् हिंदी भाषायाः महापंडितः संस्कृतस्यापि अत्यन्तमेव वरेण्य आचार्यः विचारकः चिन्तकः समीक्षकः आचार्य प्रसाद द्विवेदी तेन परामृष्टः। एतादृशी उदारा व्यापका च दृष्टिर्वर्तते अस्य गणेश कवेः। कन्नड भाषायाः नैके कवयः विद्वांसः अत्र चर्चिताः सन्ति, ते सर्वे गणेशस्य कृते स्पृहणीयाः सन्ति। संस्कृत भाषायाः अपि नाना महाकवयः विद्वांसश्च आचार्याश्च तेन अत्र चर्चिताः। केवलं मम तावत् विप्रतिपत्तिर्वर्तते। विक्रमार्क भूपतेश्चंद्रगुप्त द्वितीयस्य समकालिकः कालिदासोऽत्र वर्णितः। मम मतौ एतत्तु न श्लिष्यते। उज्जयिन्यां विक्रमादित्यस्य काले प्रथम शतक ईसा पूर्वं कालिदासः आविर्बभूव इति अहं मन्ये। तत् पारंपरिकं मतं वर्तते, तत्र प्रमाणान्यपि सन्ति, तत्र चर्चायाः अवकाशः अत्र न वर्तते। किन्तु संस्कृत साहित्यस्य, कन्नड साहित्यस्य, हिंदी साहित्यस्यापि या यात्रा प्रतिभादूत्या संपादिता सा सर्वथा अनुकरणीया यात्रा वर्तते। तृतीयः ग्रन्थः वर्तते छन्दोगतिः। विदुषा श्रीमता सेडियापु कृष्णभट्टेन कन्नड़ भाषायां ग्रन्थः अयं प्रणीतः। तस्य संस्कृतानुवादः अत्यन्तमेव उज्ज्वलः, प्रौढिप्रकर्ष समवेतः अनुवादः वीएन शशिकिरणेन विहितः। सर्वथा अयम् अभिनन्दनीयः वर्तते पंडितः शशिकिरणः। यद्यपि संस्कृतं यथा अहं जानामि कस्मिंश्चित् महाविद्यालये विश्वविद्यालये नाधीतवान्, विज्ञानक्षेत्रे कार्यं करोति, किन्तु कीदृशी प्रौढी, एतादृशी प्रौढी पंडितेष्वपि प्रायशः न उल्लसति। तो अयं च ग्रन्थः छन्दोगतिरिति संस्कृतानुवादग्रन्थः कुवेम्पु भाषा भारती प्राधिकरणेन
प्राधिकारेण बेंगलूरुतः प्रकाशितः। एतस्मिन्नेव वर्षे प्रतिभादूतं छन्दोगतिः इति ग्रन्थद्वयं प्रकाशितं। भागवतस्य यः अनुवादः मया प्राप्तः, खण्डत्रयं यत् प्राप्तं श्रीमद्भागवत संस्करणस्य, तत्र विगतवर्षस्य प्रकाशनवर्षः विगतवर्ष 1920 इति सूचितः, किन्तु मया अद्यैव खण्डत्रयं प्राप्तं। महानयम् अनुग्रहः तेषां पंडितानां वर्तते। तैः स्नेहवशात् मत्कृते प्रेषितम्। अन्याभ्यो भाषाभ्यः संस्कृते काव्यकथोपन्यासादि साहित्यं प्रचुरम् अनूद्य प्रकाशितां सम्प्रति नीयते साम्प्रतिकैः संस्कृत साहित्य सर्जकैः, किन्तु अन्यासु भारतीय भाषासु विशेषतः यद् वैज्ञानिकं विचार प्रधानं शास्त्रीयं यद् वाङ्मयं वर्तते, तत् संस्कृतज्ञैः संस्कृतपण्डितैः प्रायशः उपेक्षते। संस्कृते एव विपुलं वाङ्मयं शास्त्रीयं वर्तते, किमर्थम् अन्यासां भाषाणां यद् दार्शनिकं वाङ्मयं वर्तते तस्य अध्ययनं कुर्मः इति धिया कदाचित् ते तथा तस्य इतर भाषा साहित्यस्य अनया धिया अध्ययनं न कुर्वन्ति इति महती न्यूनता वस्तुतः वर्तते। यतो हि अन्यासु भाषासु वस्तुतः ते अन्यासां भाषाणां लेखकाः साहित्यकाराः न सन्ति, संस्कृतस्यैव ते सन्ततयः सन्ति, संस्कृतस्यैव ज्ञानप्रवाहात् प्रादुर्भूताः ते सन्ति। विद्यानिवासमिश्रो वा स्यात्, हजारीप्रसाद द्विवेदी वा स्यात्, अयं सेडियाप्पु श्रीकृष्णभट्टो वा स्यात्, ते सर्वे सुरभारत्याः अमरपुत्राः सन्ति, किन्तु देशभाषायां ते रचनां कुर्वन्ति, देशभाषायां ते शास्त्रीयं वाङ्मयं प्रणयन्ति। यतो हि तत्र यथा समुल्लासः तेषां सरस्वत्याः सञ्जायते, तथा कदाचित् संस्कृते न जायेत। यथा हजारीप्रसाद द्विवेदी निरर्गलं निर्बाधं ललितनिबन्धेषु सरस्वतीं प्रवाहयति। का कथा वर्तते संस्कृते, तु तादृशी संभावना न इदानीमपि वर्तते। यथा विद्यानिवासमिश्रस्य निबन्धाः हिंदी भाषायां सन्ति, तथा संस्कृते न कुत्रापि दृश्यन्ते इति अस्माभिः न्यूनता तु स्वीकरणीया। तत्र यः सरस्वत्याः समुल्लासः वर्तते, ज्ञानप्रवाहः अन्यासु भाषासु संस्कृत सरस्वत्याः यः वर्तते, स तु अवश्यमेव अवेक्षणीयः। संस्कृतेपि ये तां तां भाषां तस्यां भाषायां वा मूलग्रन्थान् नैव अध्येतुं शक्नुयुः, तादृशानां छात्राणां जिज्ञासूनां कृते संस्कृतेपि अनुवाद कर्मणा तेषां ग्रन्थानाम् अवश्यमेव प्रस्तुतिर्भवेत् इति अपेक्षते, इति अपेक्षा काचन जागर्ति। इयम् अपेक्षा एतादृशानां विज्ञानां पंडितानाम् उद्यमेन इदानीं तुष्यति इति महान् उत्कण्ठा निर्भरस्य परितोषस्य विषयो वर्तते। शशिकिरणस्य वस्तुतः महानयम् उद्यमः सर्वथा अभिनन्दनार्हो वर्तते। कृष्णभट्टस्य कन्नडग्रन्थः एदं प्राथम्येन संस्कृते एव अनुवादं प्राप्तवान् इत्यपि सुरभारत्याः सौभाग्यम्। अस्य ग्रन्थस्य सौभाग्यं वर्तते वा न वा इति अहं न वक्तुं पारयामि, किन्तु अस्माकं सौभाग्यम्, अस्माकं संस्कृतज्ञानां सौभाग्यं संस्कृतसाहित्यस्यापि सौभाग्यं यद् संस्कृतसाहित्यं समृद्धिं नीतम् अनेन अनुवादेन। यतो हि प्रायशः अखर्व गर्व बर्बरैः पंडितैः क्वचित् एतत् कथ्यते यत् अयं ग्रन्थः संस्कृते अनूदितः इति यस्याः भाषायाः ग्रन्थः आसीत् तस्याः भाषायाः सौभाग्यं। सः ग्रन्थः इदानीम् अजरामरतां गतः। अहं तु एवं न वच्मि, किन्तु संस्कृतस्य संस्कृतपण्डितानाम् अस्मादृशानां पण्डितानां वा सौभाग्यम् एतद् वर्तते यद् अयं ग्रन्थः संस्कृते उपलभ्यते, अस्माभिः अध्येतुं शक्यते। छन्दो विषयकाणि नाना पुस्तकानि इतः पूर्वम् ऊनविंश शतके विंश शतके च बहूनि प्रणीतानि। संस्कृतेपि नवीन शास्त्र ग्रन्थानां छन्दशास्त्र विषयकाणां रचना संजाता। तत्र छन्दो मीमांसा इति ग्रन्थः अत्यन्तमेव महनीयः ग्रन्थः महामहोपाध्याय मधुसूदन ओझा वर्याणां वर्तते। समग्रस्य छन्दशास्त्रस्य सर्वथा नवीनं संस्करणम् एतैः कृतम्। नवसंस्कारं तत्र व्यधायि एतैः पंडितैः।
एवमेव छन्दस्सन्दोहः इति कश्चन ग्रन्थः दत्तदीनेशचन्द्रस्य वर्तते। अयं महाकविः वर्तते, अत्यन्तमेव महनीयः कविर्वर्तते दत्तदीनेशचन्द्रः। तस्य बङ्गविभावरी, सुभाषगौरवं, रवीन्द्रप्रतिभा इति एतादृशानि काव्यानि संस्कृते विरचितानि प्राप्यन्ते। यद्यपि आङ्ग्लभाषायाः आचार्यः आसीत्, किन्तु संस्कृते अनितरसाधारणी गतिर्वर्तते तस्य, रचनाशक्तिर्वर्तते तस्य। छन्दस्सन्दोहः इति तस्य यः ग्रन्थः वर्तते, लघुपुस्तकमेव वर्तते, किन्तु प्रायशः 30 प्रायाणां छन्दसां तेन तत्र विचारः कृतः। नवीनानि कानिचित् छन्दांसि परिकल्पितानि, सोदाहरणं विवेचितानि, अत्यन्तमेव स्पृहणीयाः प्रयोगाः तेन छन्दो रचनायां विहिताः सन्ति। एवमेव छन्दः कौस्तुभः इति राधा दामोदरस्य संस्कृते प्रणीतः ग्रन्थः नवीनः वर्तते। हिंदी भाषायाम् अत्यन्तमेव विपुलकायः ग्रन्थः वर्तते, शोधोपयोगी ग्रन्थः वर्तते, छन्दशास्त्र का इतिहास विद्वद्वरेण्यस्य श्रीकिशोर मिश्रस्य वर्तते। एते ग्रन्थाः प्राप्यन्ते। किन्तु सेडियापु श्रीकृष्ण भट्टस्य यः ग्रन्थः वर्तते, महाग्रन्थो नास्ति, आकारेण तु लघु वर्तते, किन्तु तत्र मौलिकं चिन्तनं, छन्दोदर्शने असाधारणी कापि गतिः तस्य पंडितस्य वर्तते। शास्त्रेषु गहना गतिरस्य वर्तते। केचन पक्षाः एव वस्तुतः अत्र छन्दशास्त्रस्य परामृष्टाः, किन्तु ये पक्षाः अत्र विचारिताः, तेषु ग्रन्थकारस्य यत् चिन्तनं वर्तते तत् चिन्तनं तेजस्विना अध्ययनेन समुज्ज्वलतां गतम्। यद्यपि छन्दो विषयकाः, छन्दशास्त्र विषयकाः अपि ये अत्यन्तमेव उपादेयाः ग्रन्थाः सन्ति, ते अनेन ग्रन्थकारेण नैव अधीताः इति प्रतीयते, अथवा नैव अत्र सन्दर्भतां प्रापिताः, नैव अत्र उल्लेखिताः। यथा प्राचीनेषु ग्रन्थेषु क्षेमेन्द्रस्य सुव्रततिलकम्, अयं तु ग्रन्थः सर्वथा नवीनामेव दिशं प्रकटीकरोति। छन्दशास्त्र विचारे सर्वथा अन्यादर्शी एव क्षेमेन्द्रस्य दृष्टिर्वर्तते। महान् आचार्यः असौ वर्तते, महाकविरपि वर्तते। तस्य कविता यथा सर्वथा नवीनमेव मार्गम् अनुसरति, तस्य आचार्यत्वमपि तथैव किमपि अलौकिकमेव वर्तते। तथैव सुव्रततिलके नाम्नि ग्रन्थे छन्दो विषयकं यत् चिन्तनं तस्य वर्तते, तत् सर्वथा अद्भुतमेव वर्तते। एतादृशं चिन्तनम् अन्येन केनापि आचार्येण तथा नैव प्रस्तुतं। भरतमुनिना क्वचित् दिक् प्रदर्शिता। नाट्यशास्त्रे 14 अध्याये 15 वा अध्याये छन्दशास्त्रं यत् तेन विचारितं भरतमुनिना, तत्र प्रत्येकं छन्दसः रसेन भावेन कः सम्बन्धः इति विचारितः। तेनैव संकेतः कश्चित् विहितः यत् कविविशेषस्य छन्दो विशेषः भवितुम् अर्हति, किन्तु अयं विचारः क्षेमेन्द्रेण यथा कृतः, अन्येन केनापि तथा न कृतः। अत्यन्तमेव सूक्ष्मा तस्य दृष्टिर्वर्तते। प्रति कवि कीदृशं कथमं वा छन्दः तस्य प्रतिभा चिनोति, कथं चिनोति, कीदृशी विशेषता प्रति कवि छन्दो विशेषे जागर्ति इति क्षेमेन्द्रः चिन्तयति। अयं च यः ग्रन्थकारः वर्तते, सेडियापु कृष्णभट्टः, अनेन तालस्य छन्दसश्च कः सम्बन्धः, तत्र विशेषः कः, तालस्य लयस्य च कः सम्बन्धः इति केचन अपरामृष्टाः उपेक्षिताः वा विषयाः अत्र सूक्ष्मेक्षिकया विचारिताः इति अत्र विशेषः वर्तते। अध्येतव्यः ग्रन्थः वर्तते। विशिष्य ये छन्दशास्त्रे दत्तरुचयः सन्ति, संस्कृतस्य प्राध्यापकाः विद्वांसो वा अन्यासां भाषाणां वा साहित्यप्राध्यापकाः विद्वांसो वा, तेषां कृते उपादेयः वर्तते। चतुर्थः ग्रन्थः उत्तरकाण्डम् इति अनुदितः अयम् उपन्यासः वर्तते। अस्य अनुवादस्य विषये मया पूर्वं चर्चा कृता वर्तते। रामकथा का विध्वंस इति शीर्षकेण हिंदी भाषायां किंचित् वक्तव्यं मया पूर्वं दत्तम्। तत्र भैरप्पा महोदयेन आधुनिकी या समाजशास्त्रीया नतत्वशास्त्रीया प्रणाली श्रिता
तया प्रणाल्या अस्माकम् इतिहासग्रन्थानां रामायणमहाभारतप्रभृतीनाम् अस्माकं परम्परागतानाम् आख्यानानां विखण्डनं विधीयमानं विध्वंसो वा क्रियमाणः कियदौचित्यं गाहते इति प्रश्नो मया तस्मिन् वक्तव्ये उपस्थापितः, तत्र विचारः कृतः। तद्वक्तव्यं तत्रैव सुधीभिः श्रोतव्यम्। अत्र तादृशं विचारं नैव करोमि। उत्तरकाण्ड इति शीर्षकेण विश्वासमहोदयेन अनुवादः कृतः। महान् परिश्रमः विश्वासमहोदयेन विहितः वर्तते। तेन ये अनुवादाः विहिताः सन्ति, कन्नडभाषायाः उपन्यासानां ग्रन्थानाम् अनुवादस्य यादृशः श्रमः विश्वासमहोदयेन विहितः, सः सर्वथा श्लाघ्यः वर्तते। किन्तु मम विप्रतिपत्तिरपि तत्र वर्तते। यतोहि या भाषा शिक्षणस्य संभाषण संस्कृत द्वारेण काचन पद्धतिः समाश्रीयते इदानीं, तत्र यादृशं संस्कृतम् अभ्यस्यते तादृशस्य संस्कृतस्य तत्र कश्चन प्रभावातिशयः अनुवादशैली या वर्तते अस्य विदुषः तत्र वर्तते। संभाषणाय तत् संस्कृतम् उपादेयं स्यात्, किन्तु साहित्यिकी या कृतिर्वर्तते, उत्कृष्टं यत् साहित्यं वर्तते, साहित्यकारस्तु वर्तते अयं भैरप्पा महोदयः, प्रथितचरः सुप्रथितः साहित्यकारः वर्तते। तस्य या दृष्टिर्वर्तते तत्र असहमतिः स्याद् वा न वा स्यात्, उपन्यासोऽपि पठनीयः वर्तते, अवश्यमेव अध्येतव्यः वर्तते, असहमतिः अस्माकं स्याद् वा न वा स्यात्। अस्याः कृते एतादृश्याः कृतेरपि अनुवादाय यादृशी भाषा अत्र गृहीता, सा भाषा तु ग्राह्या न स्यात् इति मम मतिर्वर्तते। मया अन्यत्रापि एतादृशाः विचाराः प्रकटीकृताः सन्ति। संस्कृतदिवसमहोत्सव भाषणं मया कृतं गते एव मासे। तद् भाषणमपि यूट्यूब् धारावाहिन्याम् अस्यामेव क्वचित् समुपलभ्येत। या पद्धतिः समाश्रीयते सा स्वागतयोग्या पद्धतिर्वर्तते। संभाषण संस्कृतस्य शिक्षणाय प्रथमं श्रवणं करणीयम्, अनन्तरं संभाषणं विधेयम्। तेन या भाषा अभ्यस्यते सा भाषा संभाषणोचिता भाषा भवति, संभाषणाय उपादेया भवति। दैनन्दिन व्यवहारोपयोगिनी भाषा अनया पद्धत्या अभ्यस्यते, किन्तु सा अर्जिता भाषा भवति। शिबिरेषु अभ्यासं कृत्वा अस्माभिः सा भाषा अर्जिता। संस्कृतस्य यः महाप्रवाहः वर्तते, संस्कृतसाहित्यस्य या महाधारा वर्तते, तस्यां स्नायं सा भाषा सहजं नाधिगता। आत्मा तया सरस्वत्या नैव पावितः। अनन्तरं च अनुवादः क्रियन्ते, अनन्तरं च संस्कृते साहित्यमपि विरच्यते। तत् कीदृशी भाषा भवति, तेन तु संस्कृतस्य महती क्षतिर्भवति इति मम ध्रुवं मतिर्वर्तते। यत् एतादृशैः उद्यमैः संस्कृतस्य क्षतिर्भविष्यति। कथं भविष्यति इति तर्केण अहं साधयितुं शक्नोमि। यदि कश्चित् धैर्यं स्यात्, कस्यचित् धैर्यं स्यात्, यतोहि क्षतिः अवश्यं भवेत्। तत्र संस्कृतभाषायाः सहजं किमपि रूपं वर्तते, तद्रूपम् अस्माभिः अभ्यस्यं स्वीकर्तव्यं। तत्र क्वचित् सन्धिः स्वयमेव सञ्जायते। वदामः वयं संस्कृतं, स्वयमेव सन्धिः सञ्जायते। अहं स्वयम् एव इति नैव वच्मि, स्वयमेव सञ्जायते इत्येव मम मुखात् सहजं निस्सरति। अहं तादृशं संस्कृतं वक्तुं नेच्छामि, तो न इच्छामि इति मम मुखात् न निस्सरति। तत्र आयासः प्रतीयते, तत्र गौरवं प्रतिभाति। एतादृशं संस्कृतं किमर्थं तत्र उत्पाद्यते कृत्रिमतया, यत्र संस्कृतस्य सहजं सौन्दर्यं विनाश्यते। संस्कृतस्य सहजा यः प्रवाहः वर्तते सः प्रवाहः अवरुध्यते। अहं वदामि, मम भाषणे स्खलनानि भवेयुः, अहं तादृशीं प्रौढीं नैव प्रकटीकरोमि, किन्तु मयापि या संस्कृतवाङ्मयस्य महाधारा वर्तते, तस्यां धारायां किञ्चित् स्नातं।
तस्याः यः गरिमा वर्तते तेनाहं परिचितोऽस्मि, अतएव तेन अहम् इति नैव वच्मि, तेनाहम् इत्येव मम मुखात् सहजं निस्सरेत्। एतादृशं संस्कृतं कृत्रिमं यदहं किमर्थं सायासं लिखेयम्। ये पाठकाः सन्ति ते स्वतः जानीयुः यत् तेन अहम् इत्येव संधि विच्छेदः स्यात्, ते अवगच्छेयुः। यदि आदौ नावगच्छन्ति तर्हि परस्ताद् अवगच्छेयुः। किन्तु संस्कृतं त्रोटयित्वा कथं प्रयोगाः क्रियन्ताम्। अत्र स्वेरिता क्वचित् गृहीता विश्वासवर्येण, क्वचित् संधिर्विहितः, क्वचित् संधिर्नैव विहितः, क्वचित् शिथिलितः, क्वचित् तत्र गाढबन्धः तत्र प्रकटीकृतः। वाचने सुखं नैव अनुभूयते। संस्कृतस्य वाचने यदि सुखं नैव अनुभूयते तर्हि संस्कृतग्रन्थस्य अध्ययनेन तत्र लयः वर्तते, तत्र गतिर्वर्तते, सरस्वती तत्रैव विलसति। अन्यथा संस्कृतं किमर्थं पठेयम्? संस्कृतं किमर्थं वयं पठामः इति विचारः करणीयः। संस्कृतं जने जने विलसतु इति तु स्वप्नः वर्तते, तस्य चर्चायाः अवकाशः अत्र नास्ति। किन्तु संस्कृतस्य यत् सौन्दर्यं, यः गरिमा, यत् उदात्त मूल्यबोधः, स तु या भाषा अस्माकं महाकविभिः विकासं नीता तस्यां भाषायां वर्तते। तो न आगतवान् न अवगच्छति इति यदि लिख्यते तर्हि सहजः प्रवाहः सुरसरस्वत्याः अवरुध्यते। नागतवान् नावगच्छति इति तत्र सहजं रूपं वर्तते। किमर्थं तत्र विकारः करणीयं स्यात्? स्वाभाविकी गतिः तेन नश्यति। पाणिनिना सन्धेर्विधानमेव किमर्थं कृतम्? अन्यासु भाषासु तादृशानि विधानानि सन्धेः नास्ति। संस्कृतभाषायाः एव अयं विशेषः वर्तते। एतद् वैभवं संस्कृतभाषायाः वर्तते। तद् वैभवम् उच्छिद्यते, बलात् उच्छिद्यते, तत्र सायासं क्रियते। एते विद्वांसः सन्ति, प्राध्यापकाः सन्ति, संस्कृतसाहित्यमपि एतैः अधीतं, किन्तु सरलं लिखेयम् इति कृत्वा बलात् छित्त्वा छित्त्वा वाक्यरचना विधीयते। बालकानां कृते पाठ्यपुस्तकं यदि ये प्रारम्भिकं संस्कृतम् अभ्यस्यन्ति तेषां कृते पाठ्यपुस्तकं यदि लेखनीयं, तत्र कामं त्रोटयित्वा वाक्यानि लिख्यन्ताम्, तत्र स्वागतार्हः उपक्रमः स्यात्। किन्तु अयं तु साहित्यिकः ग्रन्थः वर्तते। अयं 5 वर्षीय 6 वर्षीय 10 वर्षीयः बालकः नैव पठेत्। अयं ग्रन्थः विज्ञैः पठिष्यते। तत्रापि एतादृशानि वाक्यानि किमर्थम् अस्माभिः लिख्यन्ते इति चिन्तनीयः विषयः कश्चन वर्तते। यतोहि बलात् एतादृशी संस्कृतभाषा अस्माभिः विकारं नीत्वा निर्मीयते। तेन आगामिन्यः सन्तत्यः, the coming generations in the next century, तेषां एतादृशी मतिः कदाचित् भविष्यति यद् या संस्कृतभाषा अभ्यस्यते स्म, यस्यां संस्कृतभाषायां 20तमे शतके 21तमे शतके साहित्यकाराः रचनां कुर्वन्ति स्म, सा संस्कृतभाषा तु कन्नडभाषायाः हिन्दीभाषायाः दासी आसीत्। यतोहि यादृशी वाक्यरचना हिन्दीभाषायाः, यादृशी वाक्यरचना कन्नडभाषायाः, तस्याः अनुकरणं कृत्वा कृत्वा अत्र रचना विधीयते। संस्कृतस्य कापि परंपरा वर्तते वाक्यरचनायाः। सा परंपरा यदि उपेक्षते तर्हि दुर्गतिः स्यात्, तर्हि क्षतिः स्यात्, अस्माकं क्षतिः स्यात्। संस्कृतभाषा अन्यासां भाषाणां पुच्छभूता प्रतीयते इति आगामिन्यः सन्ततयः कथयिष्यन्ति। बहूनि उदाहरणानि मया अत्र लिखितानि सन्ति। अत्र अनेकत्र सहना शब्दः प्रयुक्तः। किञ्चित् सहनया आलोचय,
एतत् आधुनिकीषु भाषासु यादृशी कथनभङ्गिर्वर्तते तस्याः अनुकरणं वर्तते। सहिष्णुता रक्षणीया इति संस्कृतेन वक्तुं शक्येत। लक्ष्मणस्य सहना मुहुर्मुहुः अत्र वर्णिता। लक्ष्मणः असहिष्णुर्जातः इत्येव कथनम् अलं स्यात्। एतादृशाः प्रयोगाः यत्र अन्यस्याः भाषायाः अन्धानुगामित्वं प्रतीयते तदा अवश्यं निर्मेयः। भवान् सम्भ्रान्तः मा भवतु। एतादृशानि वाक्यानि अत्र अनेकत्र दृश्यन्ते। अलं सम्भ्रमेण इत्येव किमर्थं नोच्येत। अत्र किं काठिन्यम् अलं सम्भ्रमेण इति यदि सर्वे जानन्ति अलम् इति पदं कुत्र कुत्र प्रयुज्यते तृतीया विभक्तिस्तत्र भवति वा इति। आप संभ्रांत मत होइए इति हिंदी वाक्यस्य कन्नड़ भाषायां या कथन रीतिर्वा वर्तते तस्या अनुवादं कृत्वा किमर्थं वयं संस्कृते लिखामः। संस्कृते स्वयमेव चिन्तनं किमर्थं न उन्मिषति। अनुवादमपि यदि क्रियेत तर्हि संस्कृत भाषा उन्मिषतु, संस्कृत वाक्य रचना उन्मिषतु, अनन्तरम् अनुवादः स्यात्। यद्यपि महान् परिश्रमः अनेन विदुषा विहितः। कन्नड़ भाषायाः साहित्यं संस्कृते आनीतं, पठनीयं साहित्यम् आनीतम् इति महती प्रशंसा मया विधीयते। भाषादृष्ट्या तु मम चेतसि यादृशी भाषा अत्र प्रायशः प्रयुक्ता सा न श्लिष्यते। पंचमः ग्रन्थः वर्तते कथा कुसुमसौरभम्। धीमता विदुषा श्रीमता नित्यानन्दमिश्रेण अयं ग्रन्थः प्रणीतः वर्तते। परसहस्रं समाभ्यः मानिता अभ्यस्ता प्रमाणीकृता या पद्धतिः भाषाशिक्षणस्य वर्तते तामुपादाय कथा कुसुम ग्रन्थस्य श्रीमदम्बिकादत्त व्यासप्रणीतस्य सौरभं संस्कृते अनेन संस्कृत जगति अनेन नित्यानन्दमिश्रेण प्रसारितम्। अनया पद्धत्या संस्कृत भाषा शिक्षणाय पुरातने काले अनयैव पद्धत्या दामोदर मिश्र वर्येण उक्तिव्यक्ति प्रकरणं नाम ग्रन्थः प्रणीतः। ऊनविंश शतकेऽपि बहवः विद्वत्तल्लजाः अत्यन्तमेव उपादेयानि पाठ्यपुस्तकानि एनां दिशम् अनुसरन्तः निन्निरे मह्यम् आदरं दत्तवद्भिः नित्यानन्दमिश्रवर्यैः। मम भूमिका हिंदी भाषायां लिखिता अत्र एतस्मिन् पुस्तके सन्नियोजिता। तस्यां भूमिकायां मया एतादृशानां पुस्तकानां तेषां सम्पादकानां च दिग्निर्देशो विहितः। कथा कुसुमम् इति पुस्तकं छात्रोपयोगी पुस्तकं महता साहित्यकारेण विद्वत्तल्लजेन महाकविना श्रीमता अंबिकादत्तव्यासेन चतुश्चत्वारिंशदुत्तर ऊनविंशशततमे वर्षे प्रणीतम्। अस्मिन्नेव वर्षे प्रकाशनमपि अस्य ग्रन्थस्य जातम्। 88 वर्षाणि पश्चादपि इयं कृतिः कियतीम् उपादेयताम् आवहति संस्कृत शिक्षणाय इति नित्यानन्दमिश्र महोदयानाम् अनेन संरम्भेण सिद्ध्यति। अंबिकादत्त व्यासः अत्यन्तमेव जागरूकः संस्कृतसेवकः आसीत्। तेन छात्रोपयोगी ग्रन्थाः अपि नैके प्रणीताः। तत्र गुप्ताशुद्धिप्रदर्शनं, ब्रजभाषायाः महाकविः, संस्कृतस्य अप्रतिमः उपन्यासकारः, कथाकारः, गद्यकारः, तेन गुप्ताशुद्धिप्रदर्शनं, पातञ्जलप्रतिबिम्बः, बालव्याकरणं, मित्रालापः, संस्कृताभ्यासपुस्तकं, शिवराज विजय संस्कृताभ्यासपुस्तकं, पुष्पहारः इत्यादीनि पुस्तकानि संस्कृतशिक्षणाय प्रणीतानि। एतेषु पुस्तकेषु तस्य काचन विशिष्टाकृतिरियं वर्तते कथाकुसुमम्। अस्माकं महाकविभिः प्रत्येकं वर्णस्य, रङ्गस्य,
नाना विच्छित्तयः नाना छवयः स्वकीयेषु काव्येषु अंकिताः निरूपिताः यथा बाणभट्टेन रक्तवर्णस्य कास्काः छवयः सन्ध्यायां भवन्ति इति अत्यन्तमेव हृद्यं निर्वद्यं वर्णनं कृतं। तथैव सुगन्धस्यापि नाना विच्छित्तयः नाना छवयः भवन्ति। नवछवयः कथा कुसुमस्य अत्र प्रसारिताः नित्यानंद मिश्र महोदयेन टीका पद्धतिभिः। तेन कथा कुसुमस्य पंचविंशतिः कथाः याः सन्ति ताः सर्वथा हृदयङ्गमायन्ते। तासां द्वारेण संस्कृतवाक्यरचना संस्कृतशैली संस्कृतलेखनप्रणाली अपि हृदयङ्गमत्वं याति इति कश्चन विशेषः अस्य ग्रन्थस्य वर्तते। नवविधाः सुगन्धकोटयो यः प्रसारं प्रापिताः सन्ति। आमोदः सुवासः समाकर्षी निर्हारी परिमलः घ्राणतर्पणः गन्धसारः इत्याद्याः। तत्र आमोदे प्रत्येकं कथायाः शाब्दिकोऽनुवादः दत्तः। सुवासे अन्यभाषागतैः आभाणकैः सूक्तिभिर्वा तस्य तारतम्यं स्थापितं। समाकर्षी इति सुगन्धः। तत्र समाकर्षिणी आङ्ग्लभाषानुवादे कुसुमसौरभस्य आकर्षणं साधितं। निर्हारी अपि सुगन्धः। तस्मिन् निर्हारिणी कथायाः पुनर्व्याप्तिः। परिमले संस्कृतटीका प्रत्येकं कथायाः दत्ता। घ्राणतर्पणे सोपज्ञैः पद्यैः ग्रन्थकृता तत्तत् कथायाः सारं प्रदत्तं। छन्दशास्त्रस्य वैविध्यं समृद्धिश्च तेन प्रणीतेषु ग्रन्थेषु विलसति। गन्धसारे अन्यासां भाषाणां काव्यानि लोकभाषायाः आभाणकाश्च पुनः उपस्थापिताः। प्रकृतकथायाः सम्पुष्टिः तैः साधिता। परीक्षायां प्रश्नोत्तरैः कथा हृदयङ्गमत्वं नीता। एताभिः नवविधाभिः शिक्षणप्रणालीभिः संस्कृतवाक्यरचनायाः विश्लेषणं विहितं। संस्कृतवाक्यरचना सर्वथा अवगता यथा स्यात् तथा प्रयतितम्। आप्टे महोदयानां संस्कृतनिबन्धपथप्रदर्शकः ग्रन्थः वर्तते। सः वस्तुतः संस्कृतगद्यरचनायाः पथप्रदर्शकः वर्तते। महान् उपकारः भवितुम् अर्हति तं ग्रन्थं ये अधीयन्ते तेषाम्। एतादृश एव ग्रन्थः अयं वर्तते यत् अम्बिकादत्तव्यासस्य या प्रौढिर्वर्तते गद्यरचनायाः यादृशी अनितरसाधारणी गतिस्तस्य वर्तते तस्याः गतेः अस्माभिः अनुसरणं कर्तुं शक्यते इति एतावदेव उक्त्वा अत्र विरमामि। महान् मत्कृते अयं प्रमोदस्य अवसरः वर्तते यत् एतादृशानां पुस्तकानाम् अवलोकनस्य लाभः मया प्राप्यते। यद्यपि यानि पुस्तकानि मया प्राप्यन्ते तेषां समेषां विषये अहं वक्तुं नैव पारयामि। अपारः संस्कृतवाङ्मयः सम्प्रति प्रकाशनं याति। ये रचनाकाराः सन्ति तेषां मयि अनुग्रहः वर्तते। ते क्वचित् स्वयमेव स्वोपज्ञानि पुस्तकानि मह्यं विसर्जयन्ति प्रेषयन्ति वा तेषां सर्वेषां कृते अहम् अधमर्णतां बिभर्मि। सर्वेभ्यो नमः।